ॐ नमस्ते केशवायैव नमस्ते भूतभावन निराकाराय कृष्णाय विष्णवे प्रभवैष्णवे आदिमध्यान्तहीनाय वासुदेवाय ते नमः सर्वज्ञानविनाशाय ज्ञानदात्रे कृपालवे लक्ष्मीपते नमस्तुभ्यं भक्तसंरक्षकाय च भक्तिप्रियाय देवाय शशशान्नमोऽस्तु ते भुक्तिमुक्तिप्रदायैव विकुण्ठपतये नमः नारायणाय शान्ताय सत्त्वयुक्ताय ते नमः वयं यः प्रदृष्टो जनार्दनः देहि विशेषेण विशेष्यदायकम् एवं स्तुतः प्रसन्नात्मा तानुवाच स्वयं हरिः सामर्थ्यं तुलं सृष्टो भविष्यति च वः सुखं तपसा सिद्धरूपाञ्च भवन्तो नात्र संशयः यद्यदिच्छ तत्तद्वः सफलं प्रभविष्यति भवत्कृतमिदं स्तोऽपि पठतां शृण्वतां चैव मत्प्रसादकरं परम् ॐ नमस्ते केशवायैव नमस्ते भूतभावन निराकाराय कृष्णाय विष्णवे प्रभविष्णवे आदिमध्यान्तहीनाय वासुदेवाय ते नमः सर्वज्ञानविनाशाय ज्ञानदात्रे कृपालवे लक्ष्मीपते नमस्तुभ्यं भक्तसंरक्षकाय च भक्तिप्रियाय देवाय शशशान्नमोऽस्तु ते भुक्तिमुक्तिप्रदायैव विकुण्ठपतये नमः नारायणाय शान्ताय सत्त्वयुक्ताय ते नमः वयं सपितरो पितरो धन्या यः प्रदृष्टो जनार्दनः वरं देहि विशेषेण सृष्टिसामर्थ्यदायकम् एवं स्तुतः प्रसन्नात्मा तानुवाच स्वयं हरिः सामर्थ्यं तुलं सृष्टो भविष्यति च वः सुखं तपसा सिद्धरूपाञ्च भवन्तो नात्र संशयः यद्यदिच्छ तत्तद्वः फलं प्रभविष्यति भवत्कृतमिदं स्तोत्रं भुक्तिमुक्तिप्रदं भवे पठतां शृण्वतां चैव मत्प्रसादकरं परम् ॐ नमस्ते केशवायैव नमस्ते भूतभावन निराकाराय कृष्णाय विष्णवे प्रभवैष्णवे आदिमध्यान्तहीनाय वासुदेवाय ते नमः सर्वज्ञानविनाशाय ज्ञानदात्रे कृपालवे लक्ष्मीपते नमस्तुभ्यं भक्तसंरक्षकाय च भक्तिप्रियाय देवाय शशशा नमोऽस्तु भुक्ति ते भुक्तिमुक्तिप्रदायैव विकुण्ठपतये नमः नारायणाय शान्ताय सत्त्वयुक्ताय ते नमः वयं सपितरो धन्या यः प्रदृष्टो जनार्दनः वरं देहि विशेषेण सृष्टिसामर्थ्यदायकम् एवं स्तुतः प्रसन्नात्मा तानुवाच स्वयं हरिः सामर्थ्यं तुलं सृष्टो भविष्यति च वः सुखं तपसा सिद्धरूपाञ्च भवन्तो नात्र संशयः यद्यदिच्छ तत्तद्वः सफलं प्रभविष्यति भवत्कृतमिदं स्तोत्रं भुक्तिमुक्तिप्रदं भवे पठतां शृण्वतां चैव मत्प्रसाद कर परं ॐ नमस्ते केशवायैव नमस्ते भूतभावन निराकाराय कृष्णाय विष्णवे प्रभविष्णवे आदिमध्यान्तहीनाय वासुदेवाय ते नमः सर्वज्ञानविनाशाय ज्ञानदात्रे कृपालवे लक्ष्मीपते नमस्तुभ्यं भक्तसंरक्षकाय च भक्तिप्रियाय देवाय शिश्यायुन्नमोऽस्तु ते भुक्तिमुक्तिप्रदायैव विकुण्ठपतये नमः नारायणाय शान्ताय सत्त्वयुक्ताय ते नमः वयं सपितरो पितरो धन्या यः प्रदृष्टो जनार्दनः वरं देहि विशेषेण सृष्टिसामर्थ्यदायकम् एवं स्तुतः प्रसन्नात्मा तानुवाच स्वयं हरिः सामर्थ्यं तुलं सृष्टो भविष्यति च वः सुखं तपसा सिद्धरूपाञ्च भवन्तो नात्र संशयः यद्यदिच्छ तत्तद्वः फलं प्रभविष्यति भवत्कृतमिदं स्तोत्रं भुक्तिमुक्तिप्रदं भवे पठतां शृण्वतां चैव मत्प्रसादकरं परम् ॐ नमस्ते केशवायैव नमस्ते भूतभावन निराकाराय कृष्णाय वैष्णवे प्रभवैष्णवे आदिमध्यान्तहीनाय वासुदेवाय ते नमः सर्वज्ञानविनाशाय ज्ञानदात्रे कृपालवे लक्ष्मीपते नमस्तुभ्यं भक्तसंरक्षकाय च भक्तिप्रियाय देवाय शशशा नमोऽस्तु ते भुक्तिमुक्तिप्रदायैव विकुण्ठपतये नमः नारायणाय शान्ताय सत्त्वयुक्तायुते नमः वयं सपितरो पितरो धन्या यः प्रदृष्टो जनार्दनः वरं देहि विशेषेण सृष्टि सामर्थ्यदायकम् एवं स्तुतः प्रसन्नात्मा तानुवाच स्वयं हरिः सामर्थ्यं तुलं सृष्टो भविष्यति च वः सुखं तपसा सिद्धरूपाञ्च भवन्तो नात्र संशयः यद्यदिच्छ तत्तद्वः सफलं प्रभविष्यति भवत्कृतमिदं स्तोत्रं भुक्तिमुक्ति पठतां शृण्वतां चैव मत्प्रसादकरं परम् ॐ नमस्ते केशवायैव नमस्ते भूतभावन निराकाराय कृष्णाय वैष्णवे प्रभविष्णवे आदिमध्यान्तहीनाय वासुदेवाय ते नमः सर्वज्ञानविनाशाय ज्ञानदात्रे कृपालवे लक्ष्मीपते नमस्तुभ्यं भक्तसंरक्षकाय च भक्तिप्रियाय देवाय शशशा नमोऽस्तु भुक्ति ते भुक्तिमुक्तिप्रदायैव विकुण्ठपतये नमः नारायणाय शान्ताय सत्त्वयुक्ताय ते नमः वयं स धन्या यः प्रदृष्टो जनार्दनः वरं देहि विशेषेण सृष्टिसामर्थ्यदायकम् एवं स्तुतः प्रसन्नात्मा तानुवाच स्वयं हरिः सामर्थ्यं तुलं सृष्टो भविष्यति च वः सुखं तपसा सिद्धरूपाञ्च भवन्तो नात्र संशयः यद्यदिच्छ तत्तद्वः सफलं प्रभविष्यति भवत्कृतमिदं स्तोत्रं भुक्तिमुक्तिप्रदं भवे पठतां शृण्वतां चैव मत्प्रसाद कर ॐ नमस्ते केशवायैव नमस्ते भूतभावन निराकाराय कृष्णाय वैष्णवे प्रभवैष्णवे आदिमध्यान्तहीनाय वासुदेवाय ते नमः सर्वज्ञानविनाशाय ज्ञानदात्रे कृपालवे लक्ष्मीपते नमस्तोभ्यं भक्तसंरक्षकाय च भक्तिप्रियाय देवाय शशशान्नमोऽस्तु भुक्ति ते भुक्तिमुक्तिप्रदायैव विकुण्ठपतये नमः नारायणाय शान्ताय सत्त्वयुक्ताय ते नमः वयं सपितरो धन्या यः प्रदृष्टो जनार्दनः वरं देहि विशेषेण सृष्टिसामर्थ्यदायकम् एवं स्तुतः प्रसन्नात्मा तानुवाच स्वयं हरिः सामर्थ्यं तुलं सृष्टो भविष्यति च वः सुखं तपसा सिद्धरूपाञ्च भवन्तो नात्र संशयः यद्यदिच्छ तत्तद्वः सफलं प्रभविष्यति भवत्कृतमिदं स्तोत्रं भुक्तिमुक्तिप्रदं भवे पठतां शृण्वतां चैव मत्प्रसाद क परम्परम्